Sri Subrahmanya Bhujangam, stanza 13 to 16. सदा शारदाक्षन्मृगाङ्कायदि स्युः, सदा शारदाक्षन्मृगाङ्कायदि स्युः, समुद्यन्त एव स्थिताश्चेत् समन्तात्, समुद्यन्त एव स्थिताश्चेत् समन्तात्, सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः, सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः, तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यं, तदास्त्वन्मुखानां ब्रुवे स्कन्दसाम्यं, सदा शारदाक्षन्मृगाङ्कायदि स्युः, समुद्यन्त एव स्थिताश्चेत् समन्तात्, सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः, तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यं। स्फुरन्मन्दहासैः सहंसानि चञ्चत्, स्फुरन्मन्दहासैः सहंसानि चञ्चत्, कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि, कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि, सुधास्यन्दिबिम्बाधराणीशसूनो, सुधास्यन्दिबिम्बाधराणीशसूनो, तवालोकये षण्मुखाम्भोरुहाणि, तवालोकये षण्मुखाम्भोरुहाणि, स्फुरन्मन्दहासैः सहंसानि चञ्चत्, कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि, सुधास्यन्दिबिम्बाधराणीशसूनो, तवालोकये षण्मुखाम्भोरुहाणि, स्फुरन्मन्दहासैः सहंसानि चञ्चत्, कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि, सुधास्यन्दिबिम्बाधराणीशसूनो, तवालोकये षण्मुखाम्भोरुहाणि। विशालेषु कर्णान्तदीर्घेष्वजस्रं, विशालेषु कर्णान्तदीर्घेष्वजस्रं, दयास्यन्दिषु द्वादशस्वीक्षणेषु, दयास्यन्दिषु द्वादशस्वीक्षणेषु, मयीषत्कटाक्षः सकृत्पातितश्चेत्, मयीषत्कटाक्षः सकृत्पातितश्चेत्, भवेक्ते दयाशीलका नाम हानिः, भवेक्ते दयाशीलका नाम हानिः, विशालेषु कर्णान्तदीर्घेष्वजस्रं, दयास्यन्दिषु द्वादशस्वीक्षणेषु, मयीषत्कटाक्षः सकृत्पातितश्चेत्, भवेक्ते दयाशीलका नाम हानिः, विशालेषु कर्णान्तदीर्घेष्वजस्रं, दयास्यन्दिषु द्वादशस्वीक्षणेषु, मयीषत्कटाक्षः सकृत्पातितश्चेत्, भवेक्ते दयाशीलका नाम हानिः। सुताङ्गोद्भवो मेऽसि जीवेति षड्धा, सुताङ्गोद्भवो मेऽसि जीवेति षड्धा, जपन्मन्त्रमीशो मुदा जिघ्रथेयान्, जपन्मन्त्रमीशो मुदा जिघ्रतेयान्, जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः, जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः, किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः, किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः, सुताङ्गोद्भवो मेऽसि जीवेति षड्धा, जपन्मन्त्रमीशो मुदा जिघ्रतेयान्, जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः, किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः, सुताङ्गोद्भवो मेऽसि जीवेति षड्धा, जपन्मन्त्रमीशो मुदा जिघ्रतेयान्, जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः, किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः।